ओम श्री परमात्मने नमः। लक्ष्मीनाथसमारम्भां नाथयामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। यदिपदिपदभृङ्गं कौशिकाब्धि सचन्द्रं षडरिपुमतशक्तं वादिसिंहार्यभक्तं कमलनयनमार्यानन्तवर्यस्य शिष्यं सकलबुधवरिष्ठं योगिराजं भजामि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत् भक्तवत्सल भगवान् को। अखिल कोटि ब्रह्मांड नायक परब्रह्म परमात्मा भगवान सर्वेश्वर वागई बांगमयी मूर्ति श्रीमद्भागवत महापुराण नित्य पाठ अंतर्गत 10 स्कंद को पाठ चलिरहेको छ। यसै स्कन्दको आज 23औं अध्यायको पाठ आरम्भ हुँदैछ। यहाँहरू श्रवण गर्दै आउनुभएकै छ। अब पाठ आरम्भ। ओम नमो भगवते वासुदेवाय। त्रयोविंशोऽध्यायः। गोपा ऊचुः राम राम महावीर्य कृष्ण दुष्ट निवारण एष वै बाधते छुन्नस्तच्छन्दिं कर्तुमर्हतः। श्रीशुक उवाच इति विज्ञापितो गोपैर्भगवान् देवकीसुतः भक्ताय विप्रभार्याय प्रसीदन्निदमब्रवीद। प्रयादते वयजनं ब्राह्मण ब्रह्मवादिनः सत्रमाङ्गिरसं नाम यासते स्वर्गकाम्यया। तत्र गत्वोदनं गोपाया च तास्मद्विसर्जिताः कीर्तयन्तो भगवत आर्यस्य वंशाभिधाम् इत्यादिष्टा भगवता गत्वा याचन्ते तथा कृताञ्जलिपुटा विप्रान् दण्डवत् पतिता भुवि। हे भूमिदेवाः शृणुत कृष्णस्यादेशकारिणः प्राप्ताञ्जानीत भद्रम्भो गोपान्नो रामचोदितान्। गासारयन्तावविदुरवोदनं रामाच्युतौ वो लसतौ बुभुक्षितौ तयोर्द्विजा ओदनमर्तेनोर्यदि श्रद्धा च वो यच्च तधर्मवित्तमाः। दीक्षायाः पशुसंस्थाय सौत्रमण्याश्च सत्तमाः अन्यत्र दीक्षितस्यापि न नमस्नन्निदुष्यति इति ते भगवद्याच्यं शृण्वन्तोऽपि न शुश्रुभुः। शूद्रासा भूरिकर्माणो बालिशा प्रतिमानिनः देशः कालः पृथक् द्रव्यं मन्त्रतन्त्रदिव्योग्नयः देवता यजमानश्च क्रतुर्धर्मसेन्मयः तं ब्रह्म परमं साक्षात् भगवन्तः मधुक्षजम्। मनुष्य दृष्ट्या दुष्प्रज्ञा मर्त्यात्मानो न मे निरे न ते यदोमिति प्रोचुर्न नीति च परन्तप। गोपा निरासाः प्रत्येत्य तथोचुः कृष्णरामयो तदुपाकर्ण्य भगवान् प्रस्य जगदीश्वरः व्याजहार पुनर्गोपान् दर्शयन् लौकिकीं गतिं मां ज्ञापयतत्पत्नीभ्यः ससङ्घर्षणम् आगतं दास्यन्ति कामम् अन्नं वः स्निग्धमयूषितादिहा। गत्वा पत्नीशालायां दृष्ट्वा सीनाः सलङ्कृताः नत्वा द्विजसतिर्गोपाः प्रसृता इदमब्रुवन् नमो वो विप्रपत्नीभ्यो निबोधवचांसिनः इतोऽपि दूरे च रता गृहिणीय सिता वयम्। गासारयन् स गोपालैः सरामो दूरमागत बुभुक्षितस्य तस्यान्नं सानुगस्य प्रतीयतां श्रुत्वाच्युतमुपायातं नित्यं तद्दर्शनोत्सुकः तद्गता क्षिप्तमनसो बभूव्रजातसम्भ्रमः चतुर्विधं बहुगुणम् अन्नमादाय वादनैः अभिशस्रुः प्रियं सर्वाः समुद्रमिव निम्नगाः निषिध्यमानः पतिभिर्भ्रातृभिर्बन्धुभिः सुतैः भगवत्युत्तमश्लोके दीर्घश्रुतधृताशया यमुनोपवने शोक नववल्लभमण्डिते विचरन्तं मृतं गोपैः साग्रजं ददृशो स्त्रियाः श्यामं हिरण्यपरिधिं वनमाल्यबर्ह धातु प्रबालनटपेशमनुव्रतांसे भिन्यस्तहस्तमितरेण दुनानमब्जं कर्णोत्पलालककपोलमुखाब्जहासम् प्रायः श्रुतप्रियतमोदय कर्णपूरैर्यस्मिन्निमग्नमनसतमदाक्षिरन्ध्रैः अन्तः प्रवेश्य शुचिरं परिरभ्यतापं प्राज्ञं यथा विमतयो विजौर्नरेन्द्र तास्तथा त्यक्तसर्वासाः प्राप्ता आत्मदिदृक्षया विज्ञाया किल दृग्द्रष्टा प्राह प्रसिदाननः स्वागतं वो महाभाग आस्यतां गर्वामगिम् यन्नोद्दिदृक्षया प्राप्ता उपपन्नमिदम् इव नन्वद्धामयि कुर्वन्ति कुशलः स्वार्थदर्शनः अहेतुक्य व्यवहितां भक्तिमात्मप्रिययथा प्राणबुद्धिमनः स्वात्मधारापत्यदनादयः यत्सम्पर्कात् प्रिया आसन् ततः कुर्वपराः प्रियः
तदियातादेव यजनं पतयो वो दिजातया स्वसत्रं पारयिष्यन्ति युष्माभिर्गृहमेदिनः पत्न्या ऊचो भैवं विभोर्हति भवान् गदितुं नृशंसं सत्यं कुरु सनिगमं तव पादमूलम् प्राप्ता वयं तुलसीदामपदापश्रेष्ठं केशैर्निपुणमतिलङ्घ्यसमस्तबन्धुन् गृह्णन्ति नो न पतया पितरौ सुता वा न भ्रातृबन्धुसुहृदा कुत एव जाने तस्माद् भवद प्रपतयो पतितात्मनां नो नान्या भवेद् गतिररिन्दम तद्विदेहि श्रीभगवानुवाच पतयो नाभ्यसूयेरन् पितृभ्रातृसुतादयः लोकाः स भूमयोपेता देवाप्यनुमन्वते न प्रीतायनुरागाय ह्यङ्गसङ्गो नृणां य तन्मनो मयि युञ्जान अचिरान्माम् अवाप्सद श्रीशुक उवाच इत्युक्तादिजपत्न्यस्ता यज्ञवाटं पुनर्गतः तेषान् सूयवः स्वाभिस्त्रिभिः शत्रमपारयन् तत्रैकापि धृता भर्त्रा भगवन्तं यथा श्रुतं हरितोपगुह्य बीजौ देयं कर्मानुबन्धनं भगवानपि गोविन्दस्तेनैवान्येन गोपकान् चतुर्विधैनाशयित्वा स्वयं च बुभुजे प्रभुः एवं लीला नरवपूर्णिलोकम् अनुशीलयन् रेमे गोगोपगोपीनां रमयन् रूपवाकृतैः अदानुस्मृत्य बिभ्रते अन्नतप्यन् कृतागस यद्विश्वेश्वरयुर्याच्या महन्मण्डृविडम्बयोः दृष्ट्वा त्रीणां भगवती कृणे भक्तिम् अलौकिकीम् आत्मानं च तया हीनम् अनुतप्ताभिर्हयन् धिक्जन्म न स्त्रिवृद्धिविद्यां धिग्व्रतं धिग्बहुग्यदां धिक्कुलं धिक्क्रियादाक्ष्यं विमुखाये तुदुक्षये नूनं भगवतो माया योगिनामपि मोहिनी यद्वयं गुरवो नृणां स्वार्थे मह्यमये द्विजाः अवोपश्यतन हरीणाम् अभिकृष्णे जगद्गुरौ दुरन्तभावं यो विद्यन् मृतभासान् गृहाभिधान् नाशान्ति जाति संस्कारो न निवासो गुरावपि न तपो नात्ममीमांसा न शौचं न क्रिया शुभः अथापि उत्तमः श्लोके कृष्णे योगेश्वरेश्वरे भक्तिर्दृढा न चास्माकं संस्कारातिमतामपि ननु स्वार्थविमूढानां प्रमतानां गृहे हया अहो न स्मारयामास गोपवाक्यैः सतां गतिः अन्यथा पूर्णकामस्य कैवल्यादाशिसां पतेः ईशितव्यैः किमस्माभिरीशसेतद्विडम्बनं हित्वान्यान् भजते यं श्रीः पादस्पर्शा सया सकृत् आत्मदोषापवर्गेण तद्याच्या जनमोहिनी देशः कालपृथक् द्रव्यं मन्त्रतन्त्रत्युजोग्नयः देवता यजमानस्य क्रतुर्धर्मस्य यन्मयः स एष भगवान् साक्षात् विष्णुर्योगेश्वरेश्वरः जातो यदुस्वित्य श्रेणमह्यपि मूढा न विद्महे अहो वयं धन्यतमा येषां नस्तादृशी स्त्रियः भक्त्या यासां मतिर्जाता अस्माकं निश्चलाहरौ नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे यन्माया मोहितधियो भ्रमामः कर्मवर्त्मसो स वै नाद्यः पुरुषः स्वमाय मोहितात्मनाम् अभिज्ञातानुभावानां छन्तुमरत्यतिक्रमम् इति स्वागमनुस्मृत्य कृष्णेते कृतहेलनाः दिदृक्षवोऽप्यच्युतयोः कंसात् भीता न चाचलन् इति स्वागमनुस्मृत्य कृष्णेते कृतहेलनाः दिदृक्षवोऽप्यच्युतयोः कंसात् भीता न चाचलन् हरि ओं तत्सदिति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे यज्ञपत्न्युद्धरणं नाम त्रयोविंशोऽध्याय। हरये नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं पुराणपुरुषोत्तमाय नमः। भक्तवत्सल भगवान को, कृष्ण भगवान को, लक्ष्मी नारायण भगवान को, मर्यादा पुरुषोत्तम श्री रामचंद्र को, लीला पुरुषोत्तम श्री कृष्णचंद्र को, भक्त और भगवान को। जय जय श्री राधे।